श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। श्रीविश्वावसु नाम संवत्सरस्य उत्तरायणे शिशिरऋतोः फाल्गुणमासे कृष्णपक्षे अद्य चतुर्थ्यां तिथौ वासराद्वासरस्तु मन्दवासरे अद्य दिवसनक्षत्रे चित्तानक्षत्रे महानक्षत्रे पूर्वभाद्रपदा नक्षत्रे कुम्भस्थिते श्रीसूर्ये तुलस्थिते चन्द्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु ग्रहेषु यथा यथास्थानानि तत्सु वृद्धिनामयोगे बालवनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोते वारावायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात् कार्यसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु, सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरि ओम। स्वस्ति।